ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वरवरद सर्वजनं मे वशमो नय स्वाहा। ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यैकरूपिण्यै ॐ नमः शिवाय। ॐ ॐ ॐ श्रीगुरुभ्यो नमः। Magalacherla Venugopala Dattatreya Swamine Om Shram Am Jam Aim Om Shram Dum Tram Ngam Om Namah Shivaya. Venu Dattatreya Nama Om Aim Draubrum Shri Venu Dattalakshmi Devyai Nama Om Hreem Ram Vishnu Shaktaye Nama. Kamalala Shri Meru Chakrama Namaha Om Purnaspanna Kumbhakalashama Namaha. Om Ham Hanumate Namaha. Om Ham Hanumate Namaha. Om Ham Hanumate Namaha. Shri Rama Jaya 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 Rama. Shri Rama Jaya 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 Rama. Shri Rama Jaya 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 Rama. Sundara Hanuman Mantra. Sundara Hanuman మంత్ర వైభవం. ఈ మంత్రాన్ని స్వయంగా బ్రహ్మదేవుడే దిగివచ్చి హనుమంతుని కీర్తిస్తూ చెప్పారు. ఈ సుందర ఆంజనేయ మంత్రంలో బ్రహ్మగా 32 నామాలతో హనుమను స్తుతి చేస్తారు. ఇందులో 5 నామాలు రహస్యనామాలు, మిగతా 27 నామాలని సుందర హనుమాన్ మంత్రంగా పిలుస్తారు. ఈ 32 నామాలతో స్వామి హనుమలో ఉన్న మంత్రమూర్తిని బ్రహ్మగారు స్తుతి చేస్తారు. సుందర హనుమాన్ మంత్రం. ఓం హం హనుమతే నమః. హనుమానంజనాసూను వాయుపుత్రో మహాబలః కపీంద్రః కంపింగళాటశ్చ లంకాదీప భయంకరః ప్రభంజనసుతః తీరః సీతాశోక వినాశకః అక్షహంతా రామసకః రామకార్యదురంధర మహౌషధగిరేర్హరి వానర ప్రాణదాయకః వాగీశతారకశ్చైవ మైనాకగిరిభంజనః నిరంజనోజితక్రోధః కదళీవన సంవృతః ఊర్ధ్వరేతా మహాసత్వః సర్వమంత్రప్రవర్తకః మహాలింగ ప్రతిష్ఠాత బాష్పకృజ్జపతాంబరః శివధ్యానపరో నిత్యం శివపూజపరాయణః. హనుమానంజనాసూనుః వాయుపుత్రో మహాబలః కపీంద్రః పింగళాష్టశ్చ లంకాదీపభయంకరः ప్రభంజనసుతః వీరः సీతాశోకవినాశకः అక్షహంతా రామసకः కామకార్యదురంధర మహౌషధగిరేర్హరివానరప్రాణదాయకः వాగీశతారకశ్చైవ మైనాకగిరిభంజనः నిరంజనోజితక్రోధः కదళీవన సంవృతः ఊర్ధ్వరేతా మహాసత్వः సర్వమంత్రప్రవర్తకः మహాలింగ ప్రతిష్ఠాతా బాష్పకృత్జపతాంబరः శివధ్యానపరో నిత్యం శివపూజపరాయణ. హనుమానంజనాసూను వాయుపుత్రో మహాబలః కపీంద్రః పింగళాక్షశ్చ లంకాద్వీపభయంకరः ప్రభంజనసుతః వీరः సీతాశోకవినాశకः అక్షహంతా రామసఖ రామకార్యదురంధరः మహౌషధగిరేర్హరివానరప్రాణదాయకः వాగీశతారకశ్చైవ మైనాకగిరిభంజనः నిరంజనోజితక్రోధः కదళీవన సంవృతः ఊర్ధ్వరేతా మహాసత్వः సర్వమంత్రప్రవర్తకः మహాలింగ ప్రతిష్ఠాతా బాష్పకృజ్జపతాంబరः శివధ్యానపరో నిత్యం శివపూజపరాయణ. హనుమానంజనాసూనో వాయుపుత్రో మహాబలः कपीन्द्रः पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतः वीरः सीताशोकविनाशकः अक्षहन्ता रामसखः रामकार्यधुरन्धर महौषधगिरेर्हरे वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनो जितक्रोधः कदलीवनसंवृतः उद्वरेता महासत्त्वः सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता बाष्पकृत्यवतां वरः शिवध्यानपरो नित्यं शिवपूजपरायणः। हनुमानञ्जनासूनो वायुपुत्रो महाबलः कवीन्द्रः पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतवीरः सीताशोकविनाशकः अक्षहन्ता रामसखः रामकार्यधुरन्धरा महौषधगिरेर्हरि वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनो जितक्रोधः कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वः सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता बाष्पकृत् जपताम्बरः शिवध्यानपरो नित्यं शिवपूजपरायणः। हनुमानञ्जनासूनो वायुपुत्रो महाबलकवीन्द्रः पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतः वीरः सीताशोकविनाशकः अक्षहन्ता रामसखः रामकार्यधुरन्धर महौषधगिरेर्हरि वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनो जितक्रोधः कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वः सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता बाष्पकृत्यवतां वरः शिवध्यानपरो नित्यं शिवपूजपरायणः। हनुमानञ्जनासूनो वायुपुत्रो महाबलकवीन्द्रः पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतः वीरः सीताशोकविनाशकः अक्षहन्ता रामसखः रामकार्यधुरन्धरः महौषधगिरेर्हरि वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनो जितक्रोधः कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वः सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता बाष्पकृत्जपतां वरः शिवध्यानपरो नित्यं जप शिवपूजपरायणः। हनुमानञ्जनासूनो वायुपुत्रो महाबलकवीन्द्रः पिङ्गलाक्षश्च लङ्काद्वीपभयङ्कर प्रभञ्जनसुतवीरः सीताशोकविनाशकः अक्षहन्ता रामसखः रामकार्यधुरन्धरा महौषधगिरेर्हरि वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनो जितक्रोधः कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वः सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता बाष्पकृत् जपतां वरः शिवध्यानपरो नित्यं शिवपूजपरायणः। हनुमानञ्जनासूनो वायुपुत्रो महाबलकवीन्द्रः पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतः वीरः सीताशोकविनाशकः अक्षहन्ता रामसखः रामकार्यधुरन्धरा महौषधगिरेर्हरि वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनो जितक्रोधः कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वः सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता बाष्पकृत् जपतां वरः शिवध्यानपरो नित्यं शिवपूजपरायणः। हनुमानञ्जनासूनो वायुपुत्रो महाबलकवीन्द्रः पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतः वीरः सीताशोकविनाशकः अक्षहन्ता रामसखः रामकार्यधुरन्धरा महौषधगिरेर्हरि वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनो जितक्रोधः कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वः सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता बाष्पकृत् जपतां वरः शिवध्यानपरो नित्यं शिवपूजपरायणः। हनुमानञ्जनासूनो वायुपुत्रो महाबलः कपीन्द्रपिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतः वीरः सीताशोकविनाशकः अक्षहन्ता रामसखः रामकार्यधुरन्धरा महौषधगिरेर्हरि वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः। निरञ्जनो जितक्रोधः कदलीवन संवृतः वोर्वरेता महासत्त्वः सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता बाष्पकृज्जपताम्बरः शिवध्यानपरो नित्यं शिवपूजपरायणः। हनुमानञ्जनासूनं वायुपुत्रो महाबलकवीन्द्रः मङ्गलाक्षश्चालङ्काद्वीपभयङ्करः प्रपञ्चनसुतवीरसीताशोकविनाशकाष्टहन्ता रामसखक्रामकार्यधुरन्धरा महोषधे गिरेर्हरि वानरप्राणदायकः वागीशदार तारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनो जितक्रोधः कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वः सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता बाष्पकृत् जपताम्बरः शिवध्यानपरो नित्यं शिवपूजपरायणः। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रः पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतवीरः सीताशोकविनाशनः विनाशकाष्टहन्ता रामासकः रामकार्यधुरन्धरा महोषधगिरेर्हरि वानरप्राणदायक वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनो जितक्रोधः कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वः सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता बाष्पकृज्जपताम्बरः शिवध्यानपरो नित्यं शिवपूजपरायणः। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रः पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतवीरः सीताशोकविनाशनष्टहन्ता रामसखः रामकार्यधुरन्धरा महोषधगिरेर्हरि वानरप्राणदायक वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनो जितक्रोधः कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वः सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता बाष्पकृज्जपताम्बरः शिवध्यानपरो नित्यं शिवपूजपरायणः। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रः पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतवीरः सीताशोकविनाशकः अष्टहन्ता रामसखः रामकार्यधुरन्धरा महोषधगिरेर्हरि वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनो जितक्रोधः कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वः सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता बाष्पकृत् जपताम्बरः शिवध्यानपरो नित्यं शिवपूजपरायण। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रः पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतवीरः सीताशोकविनाशकः अष्टहन्ता रामसखः रामकार्यधुरन्धरा महोषधगिरेर्हरि वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनो जितक्रोधः कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वः सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता बाष्पकृज्जपताम्बरः शिवध्यानपरो नित्यं शिवपूजपरायणः। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रः पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतवीरः सीताशोकविनाशकः अष्टहन्ता रामसखः रामकार्यधुरन्धरा महोषधगिरेर्हरि वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनो जितक्रोधः कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वः सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता बाष्पकृत् जपताम्बरः शिवध्यानपरो नित्यं शिवपूजपरायणः। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रः पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतवीरः सीताशोकविनाशनः विनाशकः अष्टहन्ता रामसखः रामकार्यधुरन्धर महोषधगिरेर्हरि वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनो जितक्रोधः कदलीवनसंवृतः। ऊर्ध्वरेता महासत्त्व सर्वमन्त्रप्रवर्तक महालिङ्ग प्रतिष्ठाता बाष्पकृत् जपतां परः विवज्ञानपरो नित्यं शिवपूजपरायणः। हनुमानञ्जनासूनो वायुपुत्रो महाबल कवीन्द्रः पिङ्गलाक्षस्याकं प्रभञ्जनसुतवीरः सीताशोकविनाशकः अट्टहन्ता रामसखः कामकार्यधुरन्धर महौषधगिरिर्हरि वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनो जितक्रोधः कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्व सर्वमन्त्रप्रवर्तक महालिङ्गप्रतिष्ठाता बाष्पकृत् परः शिवध्यानपरो नित्यं शिवपूजपरायणः। हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः कवीन्द्रः पिङ्गलाक्षश्चालङ्काद्वीपभयङ्करः प्रभञ्जनसुतवीरः सीताशोकविनाशकः अट्टहन्ता रामसखः रामकार्यधुरन्धर महौषधगिरिर्हरि वानरप्राणदायक वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनोजितक्रोधः मन्त्रकदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वः सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता बाष्पकृत् जपतां परः शिवध्यानपरो नित्यं शिवपूजपरायणः। हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः कवीन्द्रः पिङ्गलाक्षश्चालङ्काद्वीपभयङ्करः प्रभञ्जनसुतवीरः सीताशोकविनाशनः रामसखः रामकार्यधुरन्धर महौषधगिरिर्हरि वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनोजितक्रोधः कदलीवना संवृतः ऊर्ध्वरेता महासत्त्वः सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता बाष्पकृत् जपतां परः शिवध्यानपरो नित्यं शिवपूजपरायणः। हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः कवीन्द्रः पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतवीरः सीताशोकविनाशकः अट्टहन्ता रामसखः रामकार्यधुरन्धर महौषधगिरिर्हरि वानरप्राणदायक वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनोजितक्रोधः कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वः सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता बाष्पकृत् जपतां परः शिवध्यानपरो नित्यं शिवपूजपरायणः। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रः पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतवीरः सीताशोकविनाशकः अट्टहन्ता रामसखः रामकार्यधुरन्धर महौषधगिरिर्हरि वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनोजितक्रोधः कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वः सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता बाष्पकृत् जपतां परः शिवध्यानपरो नित्यं शिवपूजपरायणः। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रः पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतवीरः सीताशोकविनाशकः अट्टहन्ता रामसखः रामकार्यधुरन्धर महौषधगिरिर्हरि वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनोजितक्रोधः कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वः सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता बाष्पकृत् जपतां परः शिवध्यानपरो नित्यं शिवपूजपरायणः। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रः पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतवीरः सीताशोकविनाशकः अट्टहन्ता रामसखः रामकार्यधुरन्धर महौषधगिरिर्हरे वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनोजितक्रोधः कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वः सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता बाष्पकृत् जपतां वरः। शिवध्यानपरो नित्यं शिवपूजपरायणः। हनुमान् अञ्जना सूनुः वायुपुत्रो महाबलः कपीन्द्रः पिङ्गलाक्षश्च लङ्काद्वीप भयङ्करः प्रभञ्जन कृतः वीरः सीताशोक विनाशकः अट्टहन्ता रामसखः रामकार्य धुरन्धर महौषध गिरिर्हरि वानर प्राणदायकः वागीश तारकश्चैव मैनाक गिरिभञ्जनः निरञ्जनो हितक्रोधः कदलीवन संवृतः ऊर्ध्वरेता महासत्त्वः सर्वमन्त्र प्रवर्तकः महालिङ्ग प्रतिष्ठात बाष्पकृत् जपताम्बरः शिवध्यान परो नित्यं शिवपूज परायणः। हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रः पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतः वीरः सीताशोकविनाशकः अट्टहन्ता रामसखः रामकार्यधुरन्धर महौषधगिरिर्हरि वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनो जितक्रोधः कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वः सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता बाष्पकृत्यवताम्बरः शिवध्यानपरो नित्यं शिवपूजपरायणः। हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रः पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतः वीरः सीताशोकविनाशकः अट्टहन्ता रामसखः रामकार्यधुरन्धर महौषधगिरेर्हरि वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनो जितक्रोधः कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वः सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता बाष्पकृत्यपताम्बरः शिवध्यानपरो नित्यं शिवपूजपरायणः। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः कवीन्द्रः पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतः वीरः सीताशोकविनाशः रामसखः रामकार्यधुरन्धर महौषधिगिरेर्हरि वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनो जितक्रोधः कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वः सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता बाष्पकृत्यपताम्बरः शिवध्यानपरो नित्यं शिवपूजपरायणः। इति सुन्दर हनुमान् मन्त्रस्तोत्रं सम्पूर्णम्। ॐ हं हनुमते नमः। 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 సుందర హనుమాన్ మంత్ర ఫలస్తుతి. ఎవరైతే సుందర హనుమాన్ మంత్రాన్ని పఠిస్తారో వారికి విసుగుటి వ్యాధి అనారోగ్యం కలగదు అని స్వయంగా బ్రహ్మగారి ఫలస్తుతి చెప్పారు. ఈ నామాలను ఎలా పలకాలో సుందర హనుమాన్ మంత్రం వైభవం ఏమిటో తెలియజేస్తున్నాను. ఆ విధంగా ఈ యొక్క సుందర హనుమాన్ మంత్రాలను పఠించి కానీ వినిన కానీ ఉదయం మధ్యాహ్నం సాయంత్రం వింటూ ఉన్నట్టయితే ఆయురారోగ్య ఐశ్వర్యాభివృద్ధి కలుగుతుంది, సర్వకార్య దిగ్విజయం కలుగుతుంది. ఆ హనుమంతుని అనుగ్రహ కటాక్ష వీక్షణాలు మీకు ఎల్లప్పుడూ ఉండాలని ఆ హనుమ సంకల్పంతో ఈ ఏకాదశి రోజు, ఈ ఏకాదశి శుక్రవారం రోజు మీకు వినిపించమని ఆ యొక్క హనుమంతుని యొక్క సంకల్ప విశేషం చేత మీకు ఈరోజు వినిపించడమైనది. శుభం భూయా. లోకా సమస్తా సుఖినో భవంతు. లోకా సమస్తా సుఖినో భవంతు. లోకా సమస్తా సుఖినో భవంతు. ఓం శాంతి శాంతి శాంతి. స్వస్తి.